ఓం నమ శివాయ. శివానందలహరిలో 21వ శ్లోకం నుండి 30వ శ్లోకం వరకు చెప్పుకుంటున్నాం. ధృతిస్తంభాధారాం దృఢగుణ నిబద్ధాం సగమనాం విచిత్రాం పద్మాఢ్యాం ప్రతిదివస సన్మార్గఘటితాం స్మరారే మచ్చేత కుటపటకుటీం ప్రాప్య విశదాం జయ స్వామిన్ శక్త్యా సహ శివగణై సేవిత విభో प्रलोभाद्यैर्दण्डाहरणपरतन्त्रोदनिगृहे प्रवेशोद्युक्तः सन् भवति बहुधा तस्करपते इमं चेतश्चोरं कथं ह्यसहे शङ्करविभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विदित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्चत्वां द्रष्टोः दिवि भुवि वहान् पक्षिमृगता मदृष्ट्वा तद्भेदं कथमिहसहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्ताञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहिति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केळीभिः मदकलमहोक्षस्य ककुदी सितं नीलग्रीवं त्रिनयनममाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमुखं कण्डपरशुम् कदा वा त्वां दृष्ट्वा गिरिसतव भव्याग्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहान् समाश्लिष्याग्राया स्फुटजलजगन्धान् परिमलं नलाभ्यां ब्रह्मेन्मोद मदमदनु भविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्ते धनपतौ गृहस्ते स्वर्भुजामर सुरविचिन्तामणिगणे शिरस्ते सीतांसो चरणयुगळस्य किल शुभे किमर्थं दास्येऽहं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिवा महादेवेति संकीर्तने सामीप्यं शिवभक्तिदुर्यजनता साङ्गत्य सम्भाषणे सालोक्यं च चराचरात्मकतानुध्याने भवानीपते सायुज्यं मम सिद्धमन्त्र भवति स्वामिन् कृतार्थोऽस्म्यहम् तत्पूजाम्बुजमर्चयामि परमत्वा चिन्तयाम्यहं तामेशं शरणं प्रजामेव च सा त्वामेव याचे विभो हिवीक्षां मेदि च चक्षां श्रीङ्का करुणा दिव्यैश्चर्यं प्रार्थितं शम्भो लोकगुरो मदीय मनसो सौख्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता वन्दे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चनगर्भितास्ति मयि चेत् बालेन्दुचूडामणि शुश्रूषां करवाणी ते पशुपते स्वामिन् त्रिलोकी गुरोः. ओम नमः शिवाय.